नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः ज्ञानकर्मसन्न्यासयोगमिति चतुर्थ अध्यायात् समुद्धृतः अष्टमः श्लोकः अहमत्र पठामि। भवन्तः आदौ श्लोकमिमं शृण्वन्तु। परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे। अथ श्लोकस्य पदच्छेदः। परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे। अनन्तरं श्लोकस्य अन्वयः। साधूनां परित्राणाय दुष्कृतां विनाशाय धर्मसंस्थापनार्थाय च अहं युगे युगे सम्भवामि। अन्ते श्लोकस्य सारांशश्च। भगवान् कृष्णः इत्थम् अर्जुनं प्रति उवाच, भो अर्जुन, सन्मार्गे सञ्चरतां साधूनां परित्राणार्थं दुर्जनानां विनाशार्थं धर्मसंरक्षणार्थं च प्रतियुगम् अहम् अवतरामि। धन्यवादः।